श्रीमते रामानुजाय नमः। श्री आदिशेषस्तवम् श्रीमद्विष्णुपदाम्बोज पीठायुतपणातलम् शेषत्वैकस्वरूपं तम् आदिशेषम् उपास्महे। अनन्ताददतं विशीर्षैः अनन्तशयनायितम् अनन्ते च पदे भान्तं तम् अनन्तम् उपास्महे। शेषे श्रियः पतिस्तस्य शेषभूतं चराचरं प्रथमोदाहृतिं तत्र श्रीमन्तं शेषमाश्रये। वन्दे सहस्रस्थानाख्या श्रीमहामणिमण्टपम् पणासहस्ररत्नौघैः दीपयन्तं पणीश्वरं शेषं सिंहासनीभूत्वा चित्रयित्वा पणावळीं वीरासनेनोपविष्टे श्रीशेषस्मिन् नदिका बभौ। पर्यङ्कीकृत्य भोगं स्वं स्वपन्तं तत्र माधवं सेवमानं सहस्राक्षं नागराजम् उपास्मये। शरदभ्ररुचि स्वाङ्क शायिता श्यामसुन्दरा शेषस्य मूर्तिराभान्ति चैत्रपर्व शशाङ्कवत्। सौमित्री भूय रामस्य गुणैर्दास्यामुपागतः शेषत्वागुणं शेषः तस्यासि नित्यकिङ्करः। हत्वा लोकान् लयाम्बोधो यदाशीशायिषुर्हरिः वटपत्रतनुः शेषः तल्पं तस्याभवत्तदा। पादुकी भूतरामस्य तदाज्ञं परिपालयन् परान्तं त्रैति शेषत्वं शेषता जानकीमपि। चिरं ह्युरुतविपिने सुखं स्वपितुमिच्छतो सीताराघवयोरासेधु पादानां पणीश्वरः। देवकी गर्भमाविश्य हरेस्त्रातासि शेषभोः सत्सन्तानार्तिनः तस्मात् त्वप्रतिष्ठां वितन्वते। गृहीत्वाश्वशिशुं यान्ति वासुदेवे व्रजं द्रुतं वर्षात्रिभूयशेषा त्वं तं ऋषिशूरन्वगाः। प्रसूनाद्भिः पणारत्नैः निकुञ्जे भयभोगिराट् राधा माधवयोरासीत् सङ्केतास्थानमुत्तमम्। भगवश्चेषभूत्यैस्त्वम् अशेषैः शेषगीयसे। आदिशेष इति श्रीमान् सार्थकं नाम ते ततः। अनन्ताश्चास्मिनाकानाम् इति गीतासु सन्नुतः अनन्तोऽनन्तकैङ्कर्या सम्पदाप्येत्यनन्तता। अहो विविधरूप्येषे शेष श्रीपतिसेवनात् सहस्रशीर्षोऽनन्तो भूत् सहस्राक्ष सहस्रपात्। हरे श्रीपादचिह्नानि धत्ते शीर्षै पणीश्वरः चिह्नानि स्वामिनो दासैः तार्ताव्यानीति बोधयन्। अनन्तसेविना सर्वे जीर्णां त्वाचमिवोरगः विमुच्या विषयासक्तिं शेषत्वे कुर्वते रतिम्। श्रीशेषानाय साहस्रीं युगापत्वारि कीर्तयन् सहस्रवदनः शेषो नूनं द्विरसनो भवत्। अन्योन्य वैरमुत्सृज्य फणीश्वर खगेश्वरौ शयनं
वाहनं विष्णोः अभूतं तत्त्वदाश्रयौ वपुः शब्दमनो दोषा विरस्य श्रुतिगोचरं दर्शयन्तं परब्रह्मं तं शेषं समुपास्मये शेषतल्पेन रङ्गेश शेषाद्रौ वेङ्कटेश्वरः अस्ति काळेश्वरः शेषभूषणेन विराजिते भागवतः शेषतया महत्वा आवेदयन्नयं शेषः गुरुस्य वामपादे विष्णोर्वाहस्य वीरकटकमाभूत् शेषपीताम्बरं विष्णोः तद्विष्णोऽमृतमम्बरं शेषवस्त्रामिति ख्यात्या भक्ता सम्मान्यतं गतं दुर्मतिं जननीं त्यक्त्वा श्रीपतिं शरणं गतः तेन दत्त्वा भूयोऽनन्तः तस्य से नित्यकिङ्करः गर्गया मुनये ज्योतिर्विद्यायां यः समुपादिशत् देवर्षिगणसम्पूज्यं तम् अनन्तम् उपास्मये वन्देऽनन्तं मुदाबान्तं रुचाश्वेतं सुरार्चितं हरिपादाब्जशरणं तदीयास्याब्जतोषणम् श्रीमते विष्णुभक्ताय शङ्खचक्रादिधारिणे वारुणी कीर्तिसहिताय अनन्तायास्तु मङ्गलम् इमं स्तुतिम् अनन्तस्य भक्त्या नित्यं पठन्ति ये सर्पबाधा न तेषां स्यात् पुत्रिणां स्युः हरे प्रियाः इति श्री आदिशेषस्तवम्